गणपतिं त्वा गणपतिं हवामहे हवामहे गणपतिं त्वा गणपतिं हवामहे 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 गणपतिं हवामहे कविं हवामहे गणपतिं हवामहे कविं गणपतिं हवामहे कविं हवामहे हवामहे कविं कवीनां कविं हवामहे हवामहे कविं कवीनां उपमश्रवस्तमं कवीनां कविं कवीनां उपमश्रवस्तमं कवीनां उपमश्रवस्तममित्यपमश्रवः ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणामिति ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते ब्रह्मणस्पतः पते ब्रह्मणस्पतः नो नः पते पतः नः नमस्ते ते नमो नमस्ते रुद्र ते नमो नमस्ते रुद्र मन्यवे रुद्र ते मन्यवे रुद्र मन्य उतो मन्यवे रुद्र मन्य उतो मन्यवे उतो ते उतो मन्यवे उतो ते उतो तैषवे उतो तैषवे नित्युतो तैषवे नमो नमः नमः नमस्ते ते नमो नमस्ते अस्तु ते नमो नमस्ते अस्तु ते अस्तु धन्वने अस्तु ते अस्तु धन्वने अस्तु धन्वने बाहुभ्यां धन्वने अस्तु धन्वने बाहुभ्यां धन्वने बाहुभ्यां उतो बाहुभ्यां धन्वने बाहुभ्यां उतो बाहुभ्यां उतते उत बाहुभ्यां उतते विधि बाहु उतोतते नमः नमो नमस्ते ते नमः नमयति नमः याते याते श्रीशस्ते याते शुभो श्रीशस्ते शिवतमा शिवतमेशस्ते शिवतमा शिवतमे शिवतमा शिवगं शिवतमे शिवतमा शिवं बभूव शिवगं शिवतमा शिवं बभूव शिवमेति शिवतमा शिवं बभूव ते बभूव शिवं बभूवते धनस्ते बभूवते धनुस्ते ते धनुः शरद्या शिवा शरद्या शरद्या शिवा शरद्या तव नो नस्तया नो रुद्रनस्तया नो रुद्र रुद्रणो नो रुद्रमृणय शिवा रुद्र शिवा तनो शिवा रुद्र शिवा तनो शिवा तनो घोरा तनो शिवा तनो घोरा घोरा पापकाशिन्य घोरा तनो घोरा पापकाशिनी घोरा पापकाशिनी पापकाशिनी यानो नस्तयातयानस्तनुवा शन्तमया तनुवा नोमस्तनुवा शन्तमया गिरिशन्त शन्तमया तनुवा शन्तमया गिरिशन्त शन्तमया गिरिशन्ताभ्यभिगिरिशन्त शन्तमया गिरिशन्ताभि शन्तमये दिशां
नीलग्रीवो
नीलग्रीवो सर्पत्यवसर्पति नीलग्रीवो विलोहितो विलोहितो नीलग्रीवो सर्पत्यवसर्पति नीलग्रीवो विलोहितः सर्पति नीलग्रीवो विलोहितो विलोहितो नीलग्रीवो नीलग्रीवो विलोहितः नीलग्रीवः विलोहित इति विलोहितः गोपा गोपा एनमेनं गोपा अदृशन् अदृशन् गोपा एनमेनं गोपा अदृशन् अदृशन् गोपा गोपा अदृशन् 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 गोपा गोपा अदृशन् अदृशन् गोपा इति गोपाः अदृशन् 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 उदाहार्यो अदृशन् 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 उदाहार्यः उदाहार्यो अदृशन् अदृशन् उदाहार्यः इत्युदाहार्यः दैनं विश्वा विश्वैनं विश्वा विश्वैनमेनं विश्वा भूतानि भूतानि विश्वैनमेनं विश्वा भूतानि विश्वभूतानि भूतानि विश्वा विश्वभूतानि सहभूतानि विश्वा विश्वभूतानि भूतानि स भूतानि भूतानि स दृष्टो दृष्टः स भूतानि भूतानि स दृष्टः दृष्टो दृष्टस्य स दृष्टो मृडयाति मृडयाति दृष्टस्य स दृष्टो मृडयाति दृष्टो मृडयाति मृडयाति दृष्टो दृष्टो मृडयाति नो नो मृडयाति दृष्टो दृष्टो मृडयाति नः मृडयाति नो नो मृडयाति मृडयाति नः नमोऽस्तु नमो नमोऽस्तु नीलग्रीवाय नीलग्रीवायास्तु नमो नमोऽस्तु नीलग्रीवाय नीलग्रीवायास्तु नीलग्रीवाय सहस्राक्षाय सहस्राक्षाय नीलग्रीवायास्तु नीलग्रीवाय सहस्राक्षाय नीलग्रीवाय सहस्राक्षाय सहस्राक्षाय नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय मीढुषे मीढुषे सहस्राक्षाय नीलग्रीवाय नीलग्रीवाय सहस्राक्षाय मीढुषे नीलग्रीवाय सहस्राक्षाय मीढुषे मीढुषे सहस्राक्षाय सहस्राक्षाय मीढुषे सहस्राक्षाय सहस्राक्षाय मीढुषे मीढुषे अथो ये अस्यास्य ये अथो ये अस्यासो ये अस्यास्य ये अस्य सत्त्वानः सत्त्वानो अस्य ये अस्य सत्त्वानः सत्त्वानो अस्यास्य सत्त्वानो अहं सत्त्वानो अस्यास्य सत्त्वानो सत्त्वानोऽहं सत्त्वानः सत्त्वानो हन्तेभ्यस्तेभ्यो अहं सत्त्वानः सत्त्वानो हन्तेभ्यः हन्तेभ्यस्तेभ्यो महन्तेभ्यो करमकरन्तेभ्यो महन्तेभ्यो करमेभ्यो करमकरन्तेभ्यस्तेभ्यो करन्नमो नमो करन्तेभ्यस्तेभ्यो करन्नमः करन्नमो नमो करमकरन्नमः नमः मुञ्च प्रप्रमुञ्च धन्मनो धन्मनो मुञ्च प्रप्रमुञ्च धन्मनः धन्मनो मुञ्च धन्मनस्त्वं तं धन्मनो मुञ्च धन्मनस्त्वं धन्मनस्त्वं तं धन्मनो धन्मनस्त्वं भयोर्भयोस्त्वं धन्मनो धन्मनस्त्वं भयोर्भयोस्त्वं भयोरात्रियोरात्रियोर्भयोस्त्वं हस्ते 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 ते हस्ते ईशवः हस्ते हस्ते ईशवः परापरेशवो हस्ते हस्ते ईशवः परापरेशवः परातास्ताः परेशवैशवः परातास्ताः परापराता भगवो भगवस्ताः परापराता भगवः भगवस्तास्ता भगवो वप वप भगवस्तास्ता भगवो वप भगवो वप वप भगवो भगवो वप भगवति भगवः वेति वप धनरवतत्यावतत्यधनस्त्वं धनरवतत्यावतत्यधनस्त्वं धनत्येत्यवतत्यधनस्त्वं धनस्त्वं सहस्राक्षसहस्राक्षत्वं धनस्त्वं सहस्राक्षसहस्राक्षत्वं सहस्राक्षसतेषु देशतेषु सहस्राक्षत्वं सहस्राक्षसतेषु सहस्राक्षसतेषु देशतेषु सहस्राक्षसहस्राक्षसतेषु सहस्राक्षसतेषु शता इषुधे शल्यानाकुं शल्यानां निषेद्य निषेद्य शल्यानां मुखा मुखा शल्यानां निषेद्य निषेद्य शल्यानां मुखा शल्यानां मुखा मुखा शल्यानाकुं शल्यानां मुखा शिव शिव मुखा शल्यानाकुं शल्यानां मुखा शिव शिवो मुखा मुखा शिवो नो न शिवो मुखा मुखा शिवो नः शिवो नो न शिव शिवो न सुमनाः सुमनाः शिव शिवो न सुमनाः सुमना नो न सुमना भव भव सुमना नो न सुमना भव भव सुमनाः सुमना भव इति सोमना
धनुर्धनुर्विद्यं विद्यं धनुः कपर्दिनः कपर्दिनो धनुर्विद्यं विद्यं धनुः कपर्दिनः कपर्दिनः कपर्दिनो धनुर्धनुः कपर्दिनो विशल्यो विशल्यः कपर्दिनो धनुर्धनुः कपर्दिनो विशल्यः विशल्यः कपर्दिनः कपर्दिनो विशल्यो बाणवान् बाणवान् विशल्यः कपर्दिनः कपर्दिनो विशल्यो बाणवान् विशल्यो बाणवान् बाणवान् विशल्यो विशल्यो बाणवागुमुतोत बाणवान् विशल्यो विशल्यो बाणवागुमुत बाणवागुमुतोत बाणवान् बाणवागुत बाणवानिति बाणवानेत्युता नेषन्नस्यास्याने शन्नने शन्नस्येष वैषवो अस्याने शन्नने शन्नस्येषवः वैषवो अस्यास्येषव आभुराभुर्षवो अस्यास्येषव आभुराभुरिषवैषव आभुरस्यास्याभुरिषवैषव आभुरस्य आभुरस्याभुराभुरस्य निषङ्गचर्निषङ्गचरस्याभुराभुरस्य निषङ्गचर्निषङ्गचरस्यास्य निषङ्गतिः याते हेतिर्हेतिस्ते याते हेतिः हेतिस्ते ते हेतिर्मेढुष्टम हेतिस्ते ते हेतिर्मेढुष्टम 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 हस्ते हस्ते मेढुष्टम हेतिर्मेढुष्टम हस्ते हस्ते मेढुष्टम हस्ते बभूव हस्ते मेढुष्टम हस्ते बभूव मेढुष्टमेति मेढुः हस्ते बभूव हस्ते हस्ते बभूव ते बभूव हस्ते बभूव ते धनुस्ते बभूव ते धनुः धनुस्ते ते धनुः अस्मान् तयास्मान् विश्वतो अस्मान् तयास्मान् विश्वतः विश्वतो अस्मान् विश्वतस्त्वन्तं विश्वतो अस्मान् विश्वतस्त्वन्तं विश्वतस्तम यक्ष्मया त्वं विश्वतो विश्वतस्तम यक्ष्मया त्वन्तम यक्ष्मया परिपद्य यक्ष्मया त्वन्तम यक्ष्मया परिपद्य यक्ष्मया परिभुज भुजपद्य यक्ष्मया परिभुज भुज नमस्ते ते नमो नमस्ते अस्तु ते नमो नमस्ते अस्तु ते अस्त्वायुधायास्तु ते बाहुभ्यां नमस्ते ते नमो बाहुभ्यां नमो नमो बाहुभ्यां तव बाहुभ्यां नमो नमो बाहुभ्यां तव बाहुभ्यां तव धन्वने तव बाहुभ्यां तव धन्वने बाहुभ्यामिति बाहुभ्यां धन्वने तव धन्वने परिपलिते धन्वनस्ते परिपलिते धन्वनस्ते ते धन्वनो हेतिर्हेतद्धन्वनस्ते ते धन्वनो हेतिः धन्वनो हेतिरस्मान् हेतिर्धन्वनो हेतिरस्मान् हेतिरस्मान् वृणक्तस्मान् हेतिरस्मान् वृणक्तु अस्मान् वृणक्तु विश्वतो वृणक्तस्मान् वृणक्तु वृणक्तु विश्वतः विश्वतः असो यगिषुधिर्योऽथो असो यगिषुधिस्तवतवे शुधिर्यो यगिषुधिस्तवतवे शुधिस्तवार आरे तवे शुधिस्तवारे आरे तव तवारे अस्मदारे तव तवारे अस्मदस्मदार आरे अस्मन्यस्मदार आरे अस्मन्यस्मदस्मन्निधे हितं तन्धे हितं हिरण्यवाहवे नमो हिरण्यवाहवे सेनान्ये हिरण्यवाहवे नमो हिरण्यवाहवे सेनान्ये हिरण्यवाहवे सेनान्ये दिशां सेनान्ये हिरण्यवाहवे सेनान्ये दिशां हिरण्यवाहवे सेनान्ये दिशां सेनान्ये दिशां सेनान्ये दिशां सेनान्ये दिशां च पतये च दिशां च पतये च नमो नमस्पतये च नमः नमो नमस्पतये नमो नमः वृक्षेभ्यो नमो वृक्षेभ्यः
हरिकेशेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो नमः वृक्षेभ्यो हरिकेशेभ्यो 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 वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पशूनां हरिकेशेभ्यो वृक्षेभ्यो वृक्षेभ्यो हरिकेशेभ्यो पशूनां हरिकेशेभ्यः पशूनां पशूनागुं हरिकेशेभ्यो हरिकेशेभ्यः पशूनां पतये पतये पशूनागुं हरिकेशेभ्यो हरिकेशेभ्यः पशूनां पतये हरिकेशेभ्यः पशूनां पतये पतये पशूनां पशूनां पतये नमो नमस्पतये पशूनां पशूनां पतये नमः पतये नमो नमस्पतये पतये नमो नमः सस्मिञ्जराय नमो नमः सस्मिञ्जराय त्विषीमते त्विषीमते सस्मिञ्जराय नमो नमः सस्मिञ्जराय त्विषीमते सस्मिञ्जराय त्विषीमते त्विषीमते सस्मिञ्जराय सस्मिञ्जराय त्विषीमते पथीनां पथीनां त्विषीमते सस्मिञ्जराय सस्मिञ्जराय त्विषीमते पथीनां त्विषीमते पथीनां पथीनां त्विषीमते त्विषीमते पथीनां पतये पतये पथीनां त्विषीमते त्विषीमते पथीनां पतये त्विषीमते त्विषीमते पतये पतये पथीनां पथीनां पतये नमो नमस्पतये पथीनां पथीनां पतये नमः नमो नमस्पतये पतये नमो नमः नमः बभ्रसाय नमो नमः बभ्रसाय विद्याधिने विद्याधिने बभ्रसाय नमो नमः बभ्रसाय विद्याधिने विद्याधिने बभ्रसाय बभ्रसाय विद्याधिने नानामन्नानां विद्याधिने बभ्रसाय बभ्रसाय विद्याधिने नानामन्नानां विद्याधिने विद्याधिने नानां पतये पतये नानां विद्याधिने विद्याधिने नानां पतये विद्याधिने नानां पतये पतये नानामन्नानां पतये नमो नमस्पतये नानामन्नानां पतये नमः नमो नमस्पतये पतये नमो नमः हरिकेशाय हरिकेशाय नमो नमो हरिकेशायोपवीतिने उपवीतिने हरिकेशाय नमो नमो हरिकेशायोपवीतिने हरिकेशायोपवीतिने उपवीतिने हरिकेशाय हरिकेशायोपवीतिने पुष्टानां पुष्टानामुपवीतिने हरिकेशाय हरिकेशायोपवीतिने पुष्टानां हरिकेशाय हरिकेशाय पुष्टानां पुष्टानामुपवीतिने उपवीतिने पुष्टानां पतये पतये पुष्टानामुपवीतिने उपवीतिने पुष्टानां पतये पुष्टानां पतये पतये पुष्टानां पुष्टानां पतये नमो नमस्पतये पुष्टानां पुष्टानां पतये नमः नमो नमस्पतये पतये नमो नमः भवस्य भवस्य नमो नमः भवस्य हेत्यै हेत्यै भवस्य नमो नमः भवस्य हेत्यै भवस्य हेत्यै हेत्यै भवस्य भवस्य हेत्यै जगतां जगतागुं हेत्यै भवस्य भवस्य हेत्यै जगतां हेत्यै जगतां जगतागुं हेत्यै हेत्यै जगतां पतये पतये जगतागुं हेत्यै हेत्यै जगतां पतये जगतां पतये पतये जगतां जगतां पतये नमो नमस्पतये जगतां जगतां पतये नमः पतये नमो नमस्पतये पतये नमो नमः नमो रुद्राय रुद्राय नमो नमो रुद्राय तथा विनः तथा विने रुद्राय नमो नमो रुद्राय तथा विने रुद्राय तथा विनः तथा विने रुद्राय रुद्राय तथा विने क्षेत्राणां क्षेत्राणां तथा विने रुद्राय रुद्राय तथा विने क्षेत्राणां तथा विने क्षेत्राणां क्षेत्राणां तथा विनः तथा विने क्षेत्राणां पतये पतये क्षेत्राणां तथा विनः तथा विने क्षेत्राणां पतये तथा विने इत्याह तथा विने क्षेत्राणां पतये पतये क्षेत्राणां क्षेत्राणां पतये नमो नमस्पतये क्षेत्राणां क्षेत्राणां पतये नमः नमो नमस्पतये पतये नमो नमः नमो नमः सूताय सूताय नमो नमः सूतायाहञ्जाय सूताय नमो नमः सूतायाहञ्जाय सूतायाहञ्जाय सूताय सूतायाहञ्जाय वनानां वनानामहञ्जाय सूताय सूतायाहञ्जाय वनानामहञ्जाय वनानामहञ्जायाहञ्जाय वनानां पतये पतये वनानामहञ्जायाहञ्जाय वनानां पतये पतये वनानां पतये नमो नमस्पतये वनानां पतये नमः नमो नमस्पतये पतये नमो नमः नमो नमः रोहिताय रोहिताय नमो नमो रोहिताय स्थपतये स्थपतये रोहिताय नमो नमो रोहिताय स्थपतये रोहिताय स्थपतये स्थपतये रोहिताय रोहिताय स्थपतये वृक्षाणां वृक्षाणां स्थपतये रोहिताय रोहिताय स्थपतये वृक्षाणां स्थपतये वृक्षाणां वृक्षाणां स्थपतये स्थपतये वृक्षाणां पतये पतये वृक्षाणां स्थपतये स्थपतये वृक्षाणां पतये वृक्षाणां पतये पतये वृक्षाणां वृक्षाणां पतये नमो नमस्पतये वृक्षाणां वृक्षाणां पतये नमः नमो नमस्पतये पतये नमो नमः नमो नमः
मन्त्रिणे मन्त्रिणे नमो नमः मन्त्रिणे वाणिजाय वाणिजाय मन्त्रिणे नमो नमः मन्त्रिणे वाणिजाय मन्त्रिणे वाणिजाय कक्षाणां वाणिजाय मन्त्रिणे वाणिजाय कक्षाणां वाणिजाय कक्षाणां पतये कक्षाणां वाणिजाय कक्षाणां पतये कक्षाणां पतये नमो नमस्पतये कक्षाणां पतये नमः नमो नमस्पतये पतये नमो नमः भुवन्तये नमो नमो भुवन्तये वायुवस्कृताय भुवन्तये नमो नमो भुवन्तये वायुवस्कृताय भुवन्तये वायुवस्कृताय औषधीनां वायुवस्कृताय भुवन्तये वायुवस्कृताय औषधीनां वायुवस्कृताय औषधीनां पतये औषधीनां वायुवस्कृताय औषधीनां पतये वायुवस्कृताय दिवारिवः कृताय औषधीनां पतये औषधीनां पतये नमो नमस्पतये औषधीनां पतये नमः पतये नमो नमः उच्चैर्घोषाय नमो नमः उच्चैर्घोषाय क्रन्दयत उच्चैर्घोषाय नमो नमः उच्चैर्घोषाय क्रन्दयते उच्चैर्घोषाय क्रन्दयते पत्तीनां क्रन्दयत उच्चैर्घोषाय क्रन्दयते पत्तीनां उच्चैर्घोषायत्युच्चैः घोषाय क्रन्दयते पत्तीनां क्रन्दयते पत्तीनां पतये पत्तीनां क्रन्दयते पत्तीनां पतये क्रन्दयत इत्याक्रन्दयते पत्तीनां पतये नमो नमस्पतये पत्तीनां पतये नमः पतये नमो नमः कृत्स्नवीताय नमो नमः कृत्स्नवीताय धावते कृत्स्नवीताय नमो नमः कृत्स्नवीताय धावते कृत्स्नवीताय धावते सत्त्वनागुं धावते कृत्स्नवीताय धावते कृत्स्नवीतायेति कृत्स्नवीताय धावते सत्त्वनागुं धावते सत्त्वनां पतये सत्त्वनां धावते सत्त्वनां पतये सत्त्वनां पतये नमो नमस्पतये सत्त्वनां पतये नमो नमस्पतये नमः सहमानाय नमो नमः सहमानाय व्याधिने सहमानाय नमो नमः सहमानाय व्याधिने सहमानाय व्याधिनीनां सहमानाय व्याधिनीनां पतये व्याधिनीनां पतये व्याधिनीनां पतये नमो नमस्पतये व्याधिनीनां पतये नमः पतये नमो नमस्पतये नमो नमः ककुभाय नमो नमः ककुभाय निषङ्गिने ककुभाय नमो नमः ककुभाय निषङ्गिने ककुभाय निषङ्गिने स्तेनानाः निषङ्गिने ककुभाय निषङ्गिने स्तेनानाः निषङ्गिने स्तेनानां पतये स्तेनानाः निषङ्गिने स्तेनानां पतये स्तेनानां पतये स्तेनानां पतये नमो नमस्पतये स्तेनानां पतये नमः नमो नमस्पतये नमो नमः निषङ्गिने नमो नमो निषङ्गिने धीमते निषङ्गिने नमो नमो निषङ्गिने धीमते निषङ्गिने धीमते तस्कराणां धीमते निषङ्गिने धीमते तस्कराणां धीमते तस्कराणां धीमते तस्कराणां पतये तस्कराणां धीमते तस्कराणां पतये तस्कराणां पतये तस्कराणां पतये नमो नमस्पतये तस्कराणां पतये नमः नमो नमस्पतये नमो नमः वञ्चते नमो नमो वञ्चते परिवञ्चते नमो नमो वञ्चते परिवञ्चते स्थायोनां परिवञ्चते स्थायोनां परिवञ्चते
परिवञ्चते परिवञ्चते स्ताजोनां पतये पतये स्ताजोनां परिवञ्चते परिवञ्चते स्ताजोनां पतये स्ताजोनां पतये पतये स्ताजोनागिस्ताजोनां पतये नमो नमस्पतये स्ताजोनागिस्ताजोनां पतये नमः नमो नमस्पतये पतये नमो नमः नमः निचैरवे निचैरवे नमो नमो निचैरवे परिचराय परिचराय निचैरवे नमो नमो निचैरवे परिचराय निचैरवे परिचराय परिचराय निचैरवे निचैरवे परिचराजारण्यानामरण्यानां परिचराय निचैरवे निचैरवे परिचराजारण्यानां निचैरवे निचैरवे परिचराजारण्यानामरण्यानां परिचराय परिचराजारण्यानां पतये पतये रण्यानां परिचराय परिचराजारण्यानां पतये परिचरायति परिचराय रण्यानां पतये पतये रण्यानामरण्यानां पतये नमो नमस्पतये रण्यानामरण्यानां पतये नमः नमो नमस्पतये पतये नमो नमः नमः नमस्काविभ्यो नमो नमस्काविभ्यो जिघागुं सद्भ्यो सद्भ्यस्काविभ्यो नमो नमस्काविभ्यो जिघागुं सद्भ्यः जिघागुं सद्भ्यस्काविभ्यस्काविभ्यो जिघागुं सद्भ्यो मुष्टदां मुष्टदां जिघागुं सद्भ्यस्काविभ्यस्काविभ्यो जिघागुं सद्भ्यो मुष्टदां जिघागुं सद्भ्यो मुष्टदां मुष्टदां जिघागुं सद्भ्यो मुष्टदां पतये पतये मुष्टदां जिघागुं सद्भ्यो मुष्टदां पतये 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 मुष्टदां मुष्टदां पतये नमो नमस्पतये मुष्टदां मुष्टदां पतये नमः नमो नमस्पतये पतये नमो नमः नमः सिमद्भ्यो नमो नमो सिमद्भ्यो नक्तमसिमद्भ्यो नमो नमो सिमद्भ्यो नक्तम् सिमद्भ्यो नक्तमसिमद्भ्यो सिमद्भ्यो नक्तञ्जरद्भ्यश्चरद्भ्यो नक्तमसिमद्भ्यो सिमद्भ्यो नक्तञ्जरद्भ्यः सिमद्भयत्य सिमद्भ्यः भ्यश्चरद्भ्यो नक्तञ्जरद्भ्यः प्रकृतानां प्रकृतानां चरद्भ्यो नक्तञ्जरद्भ्यः प्रकृतानां प्रकृतानां चरद्भ्यश्चरद्भ्यः प्रकृतानां पतये पतये प्रकृतानां चरद्भ्यश्चरद्भ्यः प्रकृतानां पतये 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 प्रकृतानां पतये नमो नमस्पतये प्रकृतानां पतये नमः प्रकृतानामिति प्रकृतानां नमो नमस्पतये पतये नमो नमः उष्णेषणे नमो नमः उष्णेषणे गिरिचराय गिरिचरायो उष्णेषणे नमो नमः उष्णेषणे गिरिचराय गिरिचरायो उष्णेषणे गिरिचराय कुलञ्चानां गिरिचरायो उष्णेषणे गिरिचराय कुलञ्चानां गिरिचराय कुलञ्चानां पतये पतये कुलञ्चानां गिरिचराय कुलञ्चानां पतये गिरिचरायेति गिरिचराय कुलञ्चानां पतये पतये कुलञ्चानां पतये नमो नमस्पतये कुलञ्चानां पतये नमः नमो नमस्पतये पतये नमो नमः महिषमद्भ्यो नमो नमः महिषमद्भ्यो धन्भाविभ्यो धन्भाविभ्यो नमो नमः महिषमद्भ्यो धन्भाविभ्यः आयच्छद्भ्यो नमो नमः आयच्छद्भ्यो विसृजद्भ्यो विसृजद्भ्यो आयच्छद्भ्यो नमो नमः आयच्छद्भ्यो विसृजद्भ्यो आयच्छद्भ्यो विसृजद्भ्यो विसृजद्भ्यो आयच्छद्भ्यो विसृजद्भ्यो विसृजद्भ्यो आयच्छद्भ्यो विसृजद्भ्यो आयच्छद्भयत्यायच्छद् विसृजद्भ्यो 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 विसृजद्भयति विसृजद्भ्यः नमो नमः नमो नमः सद्भ्यो सद्भ्यो नमो नमः सद्भ्यो विद्यद्भ्यो वेद्यद्भ्यो सद्भ्यो नमो नमः सद्भ्यो विद्यद्भ्यो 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 विद्यद्भ्यश्च अस्यद्भयत्यस्य विद्यद्भ्यो विद्यद्भ्यश्च विद्यद्भ्यो विद्यद्भ्यश्च विद्यद्भयति विद्यते
गणपति
विरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो नमो नमो विरूपेभ्यो विश्वरूपेभ्यः विरूपेभ्यो विश्वरूपेभ्यो विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यश्च विश्वरूपेभ्यो विरूपेभ्यो विरूपेभ्यो विश्वरूपेभ्यश्च विरूपेभ्यः दिवि रूपेभ्यः विश्वरूपेभ्यश्च विश्वरूपेभ्यो विश्वरूपेभ्यश्च विश्वरूपेभ्यो विश्वरूपेभ्यश्च विश्वरूपेभ्यः दिवि विश्वरूपेभ्यः नमो नमः नमो नमः नमो नमः नमो महद्भ्यो महद्भ्यो नमो नमो महद्भ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो नमो नमः महद्भ्यः क्षुल्लकेभ्यः महद्भ्यः क्षुल्लकेभ्यः क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यश्च क्षुल्लकेभ्यो महद्भ्यो महद्भ्यः क्षुल्लकेभ्यश्च महद्भ्यः महदेभ्यः क्षुल्लकेभ्यश्च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च वश्च क्षुल्लकेभ्यः क्षुल्लकेभ्यश्च नमो नमो नमः नमो नमः नमो नमः नमः रथिभ्यो रथिभ्यो नमो नमः रथिभ्यो रथेभ्यो रथेभ्यो रथिभ्यो नमो नमः रथिभ्यो रथेभ्यः रथिभ्यो रथेभ्यो रथेभ्यो रथिभ्यो रथिभ्यो रथेभ्यश्च रथेभ्यो रथिभ्यो रथिभ्यो रथेभ्यश्च रथेभ्यगिति रथेभ्यः रथेभ्यश्च रथेभ्यो रथेभ्यश्च वस्ता रथेभ्यो रथेभ्यश्च नमो नमः नमो नमः नमो नमः नमो नमः नमो रथेभ्यो रथेभ्यो नमो नमो रथेभ्यो रथमदिभ्यो रथमदिभ्यो रथेभ्यो नमो नमो रथेभ्यो रथमदिभ्यः रथमदिभ्यो रथमदिभ्यो रथेभ्यो रथेभ्यो रथमदिभ्यश्च रथमदिभ्यो रथेभ्यो रथेभ्यो रथमदिभ्यश्च रथमदिभ्यश्च रथमदिभ्यो रथमदिभ्यश्च वापश्च रथमदिभ्यो रथमदिभ्यश्च वाह रथमदिभ्यगिति रथमदिभ्यः नमो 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 नमः सेनाभ्यः सेनाभ्यो नमो नमः सेनाभ्यः सेनानिभ्यः सेनानिभ्यः सेनाभ्यो नमो नमः सेनाभ्यः सेनानिभ्यः सेनाभ्यः सेनानिभ्यः सेनानिभ्यः सेनाभ्यः सेनाभ्यः सेनानिभ्यश्च सेनानिभ्यः सेनाभ्यः सेनाभ्यः सेनानिभ्यश्च सेनानिभ्यश्च सेनानिभ्यः सेनानिभ्यश्च वश्च सेनानिभ्यः सेनानिभ्यश्च वः सेनानिभ्यः सेनानिभ्यः नमो नमः नमो नमः क्षत्रिभ्यः क्षत्रिभ्यो नमो नमः क्षत्रिभ्यः संग्रहेतृभ्यः संग्रहेतृभ्यः क्षत्रिभ्यो नमो नमः क्षत्रिभ्यः संग्रहेतृभ्यः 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 क्षत्रिभ्यः क्षत्रिभ्यः संग्रहेतृभ्यश्च संग्रहेतृभ्यः क्षत्रिभ्यः क्षत्रिभ्यः संग्रहेतृभ्यश्च क्षत्रिभ्यश्च संग्रहेतृभ्यः संग्रहेतृभ्यश्च वश्च संग्रहेतृभ्यः संग्रहेतृभ्यश्च संग्रहेतृभ्यः संग्रहेतृभ्यः नमो नमः स्तक्षभ्यस्तक्षभ्यो नमो नमस्तक्षभ्यो रथकारेभ्यो रथकारेभ्यस्तक्षभ्यो नमो नमस्तक्षभ्यो रथकारेभ्यः रथकारेभ्यो रथकारेभ्यस्तक्षभ्यस्तक्षभ्यो रथकारेभ्यश्च रथकारेभ्यस्तक्षभ्यस्तक्षभ्यो रथकारेभ्यश्च रथकारेभ्यश्च रथकारेभ्यो रथकारेभ्यश्च वश्च रथकारेभ्यो रथकारेभ्यश्च रथकारेभ्यः नमो नमः कुलालेभ्यो नमो नमः कुलालेभ्यः कर्मालेभ्यः कर्मालेभ्यः कुलालेभ्यो नमो नमः कुलालेभ्यः कर्मालेभ्यः कुलालेभ्यः कर्मालेभ्यः कर्मालेभ्यः कुलालेभ्यः कुलालेभ्यः कर्मालेभ्यश्च कर्मालेभ्यः कुलालेभ्यः कुलालेभ्यः कर्मालेभ्यश्च कर्मालेभ्यश्च कर्मालेभ्यः कर्मालेभ्यश्च वावश्च कर्मालेभ्यः कर्मालेभ्यश्च वाह नमो नमः नमो नमः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यो निषादेभ्यः पुञ्जिष्टेभ्यो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यः निषादेभ्यो निषादेभ्यः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यश्च निषादेभ्यः पुञ्जिष्टेभ्यः पुञ्जिष्टेभ्यो निषादेभ्यश्च निषादेभ्यश्च निषादेभ्यो निषादेभ्यश्च वावश्च निषादेभ्यो निषादेभ्यश्च वाह नमो नमः शतृभ्यो नमो नमः शतृभ्यो धन्वगर्भ्यो धन्वगर्भ्यै शतृभ्यो नमो नमः शतृभ्यो धन्वगर्भ्यः धन्वगर्भ्यो धन्वगर्भ्यै शतृभ्यो धन्वगर्भश्च धन्वगर्भ्यै शतृभ्यो धन्वगर्भश्च धन्वगर्भ्यो धन्वगर्भश्च वावश्च धन्वगर्भ्यो धन्वगर्भश्च नमो नमः
नमो नमः मृगयुभ्यः स्वनिभ्यः स्वनिभ्यः मृगयुभ्यो नमो नमः मृगयुभ्यः स्वनिभ्यः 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 मृगयुभ्यः मृगयुभ्यः स्वनिभ्यश्च स्वनिभ्यः मृगयुभ्यः मृगयुभ्यः स्वनिभ्यश्च मृगयुभ्यैः मृगयोभ्यः स्वनिभ्यः स्वनिभ्यश्च वावश्च स्वनिभ्यः स्वनिभ्यश्च वाः स्वनिभ्यः नमो नमः नमो नमः स्वभ्यो नमो नमः स्वभ्यः स्वपदिभ्यः स्वपदिभ्यः स्वभ्यो नमो नमः स्वभ्यः स्वपदिभ्यः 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 स्वभ्यः स्वभ्यः स्वपदिभ्यश्च दशपदिभ्यः स्वभ्यः स्वभ्यः स्वपदिभ्यश्च स्वपदिभ्यः स्वपदिभ्यश्च वावश्च स्वपदिभ्यः स्वपदिभ्यश्च वाः नमो नमः नमो नमः नमो नमः भवाय भवाय नमो नमः भवाय च भवाय नमो नमः भवाय च भवाय च रुद्राय रुद्राय च भवाय भवाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः नमस्ते नमः सर्वाय सर्वाय नमस्ते नमः सर्वाय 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 नमो नमः सर्वाय च सर्वाय नमो नमः सर्वाय च सर्वाय सर्वाय च पशुपतये पशुपतये च सर्वाय सर्वाय च पशुपतये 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 च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमः पशुपतये पशुपतये च नमः नमो नमस्ते नमो नीलग्रीवाय नीलग्रीवाय नमस्ते नमो नीलग्रीवाय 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 नमो नमो नीलग्रीवाय च नीलग्रीवाय नमो नमो नीलग्रीवाय च नीलग्रीवाय च नीलग्रीवाय नीलग्रीवाय च श्रीकण्ठाय श्रीकण्ठाय च नीलग्रीवाय नीलग्रीवाय च श्रीकण्ठाय नीलग्रीवाय च नीलग्रीवाय श्रीकण्ठाय श्रीकण्ठाय च श्रीकण्ठाय च श्रीकण्ठाय च श्रीकण्ठाय च श्रीकण्ठाय श्रीकण्ठाय नमो नमः श्रीकण्ठाय श्रीकण्ठाय नमः श्रीकण्ठाय श्रीकण्ठाय नमो नमः कपर्दिने कपर्दिने नमस्ते नमः कपर्दिने नमः कपर्दिने कपर्दिने नमो नमः कपर्दिने कपर्दिने नमो नमः कपर्दिने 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 व्यक्तकेशाय व्यक्तकेशाय कपर्दिने कपर्दिने व्यक्तकेशाय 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 नमो नमः व्यक्तकेशाय व्यक्तकेशाय नमः व्यक्तकेशाय व्यक्तकेशाय नमः सहस्राक्षाय सहस्राक्षाय नमश्च नमः सहस्राक्षाय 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 नमो नमः सहस्राक्षाय सहस्राक्षाय नमो नमः सहस्राक्षाय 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 शतधन्वने शतधन्वने सहस्राक्षाय सहस्राक्षाय शतधन्वने सहस्राक्षाय सहस्राक्षाय शतधन्वने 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 नमो नमश्च शतधन्वने शतधन्वने नमः शतधन्वने इति शतधन्वने नमस्ते नमो गिरिशाय गिरिशाय नमस्ते नमो गिरिशाय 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 नमो नमः गिरिशाय च गिरिशाय नमो नमः गिरिशाय च गिरिशाय गिरिशाय शिवविष्टाय शिवविष्टाय गिरिशाय गिरिशाय शिवविष्टाय शिवविष्टाय च शिवविष्टाय च शिवविष्टाय च शिवविष्टाय च शिवविष्टाय शिवविष्टाय नमो नमस्ते शिवविष्टाय शिवविष्टाय नमः शिवविष्टाय नमस्ते नमो मेढुष्टमाय मेढुष्टमाय नमस्ते नमो मेढुष्टमाय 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 नमो नमः मेढुष्टमाय च मेढुष्टमाय नमो नमः मेढुष्टमाय च मेढुष्टमाय मेढुष्टमाय चेषुमते चेषुमते मेढुष्टमाय मेढुष्टमाय चेषुमते मेढुष्टमायेति मेढोः तमाय चेषुमते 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 च नमो नमश्चेषुमते चेषुमते च नमः नमस्ते नमो ह्रस्वाय ह्रस्वाय नमस्ते नमो ह्रस्वाय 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 नमो नमः ह्रस्वाय च ह्रस्वाय नमो नमः ह्रस्वाय च ह्रस्वाय ह्रस्वाय जवा मनाय ह्रस्वाय ह्रस्वाय जवा मनाय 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 च जवा मनाय च जवा मनाय च जवा मनाय च मनाय च जवा मनाय च नमो नमस्ते वा मनाय च नमः नमस्ते नमो बृहते बृहते नमस्ते नमो बृहते बृहते
बृहदे बृहदे नमो नमः बृहदे तद बृहदे नमो नमः बृहदे च बृहदे बृहदे च वर्षीयसे वर्षीयसे च बृहदे बृहदे च वर्षीयसे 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 तद वर्षीयसे तद वर्षीयसे तद वर्षीयसे च वर्षीयसे वर्षीयसे नमो नमश्च वर्षीयसे वर्षीयसे च नमः नमश्च नमो वृद्धाय वृद्धाय नमश्च नमो वृद्धाय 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 नमो नमः वृद्धाय च वृद्धाय नमो नमः वृद्धाय च वृद्धाय वृद्धाय च संवर्धने संवर्धने च वृद्धाय वृद्धाय च संवर्धने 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 च संवर्धने च संवर्धने च संवर्धने च संवर्धने च संवर्धने संवर्धने च नमो नमश्च संवर्धने संवर्धने च नमः नमश्च नमो अग्रियाय अग्रियाय नमश्च नमो अग्रियाय अग्रियाय नमो नमः अग्रियाय च चाग्रियाय नमो नमः अग्रियाय च अग्रियाय च चाग्रियाय अग्रियाय च प्रथमाय प्रथमाय चाग्रियाय अग्रियाय च प्रथमाय प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय च प्रथमाय प्रथमाय च नमो नमश्च प्रथमाय प्रथमाय च नमः नमश्च नमः आशवे नमश्च नमः आशवे आशवे नमो नमः आशवे च चाशवे नमो नमः आशवे च आशवे च धीराय धीराय आशव आशवे च धीराय धीराय च धीराय च धीराय च धीराय च धीराय नमो नमश्च धीराय धीराय नमः नमश्च नमः शीघ्रियाय शीघ्रियाय नमश्च नमः शीघ्रियाय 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 नमो नमः शीघ्रियाय शीघ्रियाय नमो नमः शीघ्रियाय शीघ्रियाय च शीघ्रियाय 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 शीघ्राय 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 नमो नमस्ते शीघ्राय शीघ्राय नमः नमस्ते नमः ऊर्म्याय ऊर्म्याय नमस्ते नमः ऊर्म्याय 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 नमो नमः ऊर्म्याय च चोर्म्याय नमो नमः ऊर्म्याय च ऊर्म्याय च चोर्म्याय ऊर्म्याय च वस्वन्याय वस्वन्याय चोर्म्याय ऊर्म्याय च वस्वन्याय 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 च वस्वन्याय च वस्वन्याय च वस्वन्याय च वस्वन्याय च वस्वन्याय वस्वन्याय नमो नमश्च वस्वन्याय वस्वन्याय नमः वस्वन्याय नमस्ते नमः स्रोतस्याय स्रोतस्याय नमस्ते नमः स्रोतस्याय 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 नमो नमः स्रोतस्याय च स्रोतस्याय नमो नमः स्रोतस्याय च स्रोतस्याय स्रोतस्याय च द्वीप्याय द्वीप्याय च स्रोतस्याय स्रोतस्याय च द्वीप्याय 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 च द्वीप्याय च द्वीप्याय च द्वीप्याय च द्वीप्याय च द्वीप्याय द्वीप्याय च ज्येष्ठाय ज्येष्ठाय नमो नमः ज्येष्ठाय च ज्येष्ठाय नमो नमः ज्येष्ठाय च ज्येष्ठाय च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय कनिष्ठाय च ज्येष्ठाय ज्येष्ठाय च कनिष्ठाय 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 च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय च कनिष्ठाय कनिष्ठाय च नमो नमश्च कनिष्ठाय कनिष्ठाय च नमः नमस्ते नमः पूर्वजाय पूर्वजाय नमस्ते नमः पूर्वजाय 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 नमो नमः पूर्वजाय च पूर्वजाय नमो नमः पूर्वजाय च पूर्वजाय च पूर्वजाय पूर्वजाय च परजाय परजाय च पूर्वजाय पूर्वजाय च परजाय पूर्वजाय च पूर्वजाय परजाय परजाय च परजाय च परजाय च परजाय च परजाय च नमो नमश्च परजाय परजाय च नमः परजाय च परजाय नमो नमश्च नमो मध्यमाय मध्यमाय नमश्च नमो मध्यमाय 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 नमो नमः मध्यमाय च मध्यमाय नमो नमः मध्यमाय च मध्यमाय चापकल्पाय अपकल्पाय च मध्यमाय मध्यमाय चापकल्पाय अपकल्पाय अपकल्पाय च अपकल्पाय च अपकल्पाय च अपकल्पाय च अपकल्पाय च अपकल्पाय अपकल्पाय च नमो नमश्च अपकल्पाय अपकल्पाय च नमः अपकल्पाय च अपकल्पाय नमो नमश्च नमो जघन्याय जघन्याय नमश्च नमो जघन्याय नमो जघन्याय जघन्याय नमो नमो जघन्याय च जघन्याय नमो नमो जघन्याय च जघन्याय जघन्याय च बुद्धियाय बुद्धियाय च जघन्याय जघन्याय च बुद्धियाय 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 च बुद्धियाय च बुद्धियाय च बुद्धियाय च बुद्धियाय च बुद्धियाय बुद्धियाय च नमो नमश्च बुद्धियाय बुद्धियाय च नमः नमो नमस्ते नमः सोभ्याय सोभ्याय नमस्ते नमः सोभ्याय सोभ्याय सोभ्याय
नमो नमः सौभ्याय च सौभ्याय नमो नमः सौभ्याय सौभ्याय च सौभ्याय सौभ्याय च प्रतिसर्याय प्रतिसर्याय च सौभ्याय सौभ्याय च प्रतिसर्याय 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 च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय च प्रतिसर्याय प्रतिसर्याय नमो नमश्च प्रतिसर्याय प्रतिसर्याय नमः सर्याय प्रतिसर्याय नमो नमश्च नमो याम्याय याम्याय नमश्च नमो याम्याय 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 नमो नमो याम्याय च याम्याय नमो नमो याम्याय च याम्याय च याम्याय याम्याय च क्षेम्याय क्षेम्याय च याम्याय याम्याय च क्षेम्याय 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 च क्षेम्याय च क्षेम्याय च क्षेम्याय च क्षेम्याय च क्षेम्याय क्षेम्याय च नमो नमश्च क्षेम्याय क्षेम्याय च नमः नमो नमस्ते नमः उर्वर्याय नमो नमः उर्वर्याय वर्याय नमो नमः उर्वर्याय च चोर्वर्याय नमो नमः उर्वर्याय च वर्याय च चोर्वर्याय वर्याय च खल्याय खल्याय चोर्वर्याय वर्याय च खल्याय खल्याय च खल्याय च खल्याय च खल्याय च खल्याय च खल्याय खल्याय च नमो नमश्च खल्याय खल्याय च नमः नमो नमस्ते नमः श्लोक्याय श्लोक्याय नमस्ते नमः श्लोक्याय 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 नमो नमः श्लोक्याय च श्लोक्याय नमो नमः श्लोक्याय च श्लोक्याय च श्लोक्याय श्लोक्याय तावसान्याय अवसान्याय श्लोक्याय श्लोक्याय तावसान्याय तावसान्याय अवसान्याय च तावसान्याय च तावसान्याय च तावसान्याय च अवसान्याय च तावसान्याय अवसान्याय च नमो नमः तावसान्याय अवसान्याय च नमः अवसान्यायेत्यवसान्याय नमस्ते नमो वन्याय वन्याय नमस्ते नमो वन्याय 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 नमो नमो वन्याय च वन्याय नमो नमो वन्याय च वन्याय वन्याय च कक्ष्याय कक्ष्याय च वन्याय वन्याय च कक्ष्याय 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 च कक्ष्याय च कक्ष्याय च कक्ष्याय च कक्ष्याय कक्ष्याय नमो नमः कक्ष्याय कक्ष्याय नमः नमः श्रवाय श्रवाय नमः श्रवाय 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 नमो नमः श्रवाय च श्रवाय नमो नमः श्रवाय च श्रवाय श्रवाय च प्रतिश्रवाय प्रतिश्रवाय च श्रवाय श्रवाय च प्रतिश्रवाय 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 च प्रतिश्रवाय च प्रतिश्रवाय च प्रतिश्रवाय च प्रतिश्रवाय च प्रतिश्रवाय प्रतिश्रवाय च नमो नमश्च प्रतिश्रवाय प्रतिश्रवाय च नमः प्रतिश्रवाय च प्रतिश्रवाय नमो नमश्च नमः आशुषेणाय आशुषेणाय नमश्च नमः आशुषेणाय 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 नमो नमः आशुषेणाय च आशुषेणाय नमो नमः आशुषेणाय च आशुषेणाय च आशुषेणाय आशुषेणाय आशुरथाय आशुरथाय आशुषेणाय आशुषेणाय आशुरथाय आशुषेणाय याशुषेणाय आशुरथाय आशुरथाय च आशुरथाय च आशुरथाय च आशुरथाय च आशुरथाय च आशुरथाय आशुरथाय च नमो नमः आशुरथाय आशुरथाय च नमः आशुरथाय याशुरथाय नमो नमः नमः शूराय शूराय नमः नमः शूराय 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 नमो नमः शूराय च शूराय नमो नमः शूराय च शूराय च शूराय शूराय जावभिन्दते भिन्दते च शूराय शूराय जावभिन्दते चावभिन्दते भिन्दते च चावभिन्दते च चावभिन्दते च चावभिन्दते च भिन्दते च जावभिन्दते भिन्दते च नमो नमः जावभिन्दते भिन्दते च नमः भिन्दते इत्यवा भिन्दते नमो नमः नमो वर्मिणे वर्मिणे नमः नमो वर्मिणे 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 नमो नमो वर्मिणे च वर्मिणे नमो नमो वर्मिणे च वर्मिणे वर्मिणे च वरोधिने वरोधिने च वर्मिणे वर्मिणे च वरोधिने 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 च वरोधिने च वरोधिने च वरोधिने च वरोधिने वरोधिने च नमो नमश्च वरोधिने वरोधिने च नमः नमश्च नमो बिल्मिने बिल्मिने नमश्च नमो बिल्मिने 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 नमो नमो बिल्मिने च बिल्मिने नमो नमो बिल्मिने च बिल्मिने बिल्मिने च कवचने कवचने च बिल्मिने बिल्मिने च कवचने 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 च कवचने च कवचने च कवचने च कवचने कवचने च नमो नमश्च कवचने कवचने च नमः नमो नमः नमः श्रुताय श्रुताय नमः नमः श्रुताय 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 नमो नमः श्रुताय च श्रुताय नमो नमः श्रुताय च श्रुताय श्रुताय च श्रुतसेनाय श्रुतसेनाय च श्रुताय श्रुताय च श्रुतसेनाय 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 च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय च श्रुतसेनाय श्रुतसेनाय च श्रुतसेनाय श्रुतसेनाय सेति च दुन्दुभ्याय दुन्दुभ्याय नमो नमो दुन्दुभ्याय च दुन्दुभ्याय नमो नमो दुन्दुभ्याय च दुन्दुभ्याय
दुन्दुभ्याय दुन्दुभ्याय जाहरण्याय हरण्याय दुन्दुभ्याय दुन्दुभ्याय जाहरण्याय हरण्याय हरण्याय च जाहरण्याय च जाहरण्याय च जाहरण्याय च हरण्याय जाहरण्याय हरण्याय नमो नमस्ताहरण्याय हरण्याय नमः हरण्यायत्या हरण्याय नमस्ते नमो धृष्टवे धृष्टवे नमस्ते नमो धृष्टवे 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 नमो नमो धृष्टवे च धृष्टवे नमो नमो धृष्टवे च धृष्टवे धृष्टवे च प्रभसाय प्रभसाय च धृष्टवे धृष्टवे च प्रभसाय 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 च प्रभसाय च प्रभसाय च प्रभसाय च प्रभसाय प्रभसाय नमो नमस्ते प्रभसाय प्रभसाय नमः प्रभसाय नमस्ते नमो दूताय दूताय नमस्ते नमो दूताय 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 नमो नमो दूताय च दूताय नमो नमो दूताय च दूताय दूताय च प्रहिताय प्रहिताय च दूताय दूताय च प्रहिताय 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 च प्रहिताय च प्रहिताय च प्रहिताय च प्रहिताय प्रहिताय नमो नमस्ते प्रहिताय प्रहिताय नमः प्रहिताय प्रहिताय नमस्ते नमो निषङ्गिने निषङ्गिने नमस्ते नमो निषङ्गिने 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 नमो नमो निषङ्गिने च निषङ्गिने नमो नमो निषङ्गिने च निषङ्गिने निषङ्गिने जयसु धीमते निषङ्गिने संगिने धीमते धीमते जयसु धीमते जयसु धीमते जयसु धीमते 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 च नमो नमस्ते धीमते धीमते च नमः नमस्ते नमस्तीक्ष्णेशवे दीक्ष्णेशवे नमस्ते नमस्तीक्ष्णेशवे नमस्तीक्ष्णेशवे दीक्ष्णेशवे नमो नमस्तीक्ष्णेशवे दीक्ष्णेशवे नमो नमस्तीक्ष्णेशवे दीक्ष्णेशवे च दीक्ष्णेशवे दीक्ष्णेशवे च युधिन आयुधिने च दीक्ष्णेशवे दीक्ष्णेशवे च युधिने दीक्ष्णेशवे दीक्ष्ण आयुधिने च युधिने च युधिने च युधिने च आयुधिने नमो नमश्चायुधिन आयुधिने नमः नमश्च नमः स्वायुधाय स्वायुधाय नमश्च नमः स्वायुधाय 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 नमो नमः स्वायुधाय स्वायुधाय नमो नमः स्वायुधाय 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 च सुधन्वने सुधन्वने च स्वायुधाय स्वायुधाय च सुधन्वने आयुधायेति सु आयुधाय सुधन्वने च सुधन्वने च सुधन्वने च सुधन्वने च सुधन्वने सुधन्वने च नमो नमस्ते सुधन्वने सुधन्वने च नमः सुधन्वने इति सुधन्वने नमो नमस्ते नमस्कृत्याय श्रुत्याय नमस्ते नमस्कृत्याय श्रुत्याय श्रुत्याय नमो नमः श्रुत्याय च श्रुत्याय नमो नमः श्रुत्याय च श्रुत्याय श्रुत्याय पथ्याय पथ्याय श्रुत्याय श्रुत्याय पथ्याय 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 च पथ्याय च पथ्याय च पथ्याय च पथ्याय पथ्याय नमो नमश्च पथ्याय पथ्याय नमः नमो नमश्च नमः काट्याय काट्याय नमश्च नमः काट्याय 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 नमो नमः काट्याय च काट्याय नमो नमः काट्याय च काट्याय च काट्याय काट्याय च नीत्याय नीत्याय च काट्याय काट्याय च नीत्याय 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 च नीत्याय च नीत्याय च नीत्याय च नीत्याय च नीत्याय नीत्याय च नमो नमश्च नीत्याय नीत्याय च नमः नमः सूत्याय सूत्याय नमस्ते नमः सूत्याय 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 नमो नमः सूत्याय च सूत्याय नमो नमः सूत्याय च सूत्याय च सूत्याय सूत्याय च सरस्याय सरस्याय च सूत्याय सूत्याय च सरस्याय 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 च सरस्याय च सरस्याय च सरस्याय च सरस्याय च सरस्याय सरस्याय नमो नमः सरस्याय सरस्याय नमः नमश्च नमो नाद्याय नाद्याय नमश्च नमो नाद्याय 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 नमो नमो नाद्याय च नाद्याय नमो नमो नाद्याय च नाद्याय च नाद्याय नाद्याय च वैशन्ताय वैशन्ताय च नाद्याय नाद्याय च वैशन्ताय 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 च वैशन्ताय च वैशन्ताय च वैशन्ताय च वैशन्ताय च वैशन्ताय वैशन्ताय च नमो नमश्च वैशन्ताय वैशन्ताय च नमः नमो नमस्ते नमः कूप्याय कूप्याय नमस्ते नमः कूप्याय कोप्याय कोप्याय नमो नमः कोप्याय च कोप्याय नमो नमः कोप्याय च कूप्याय च कूप्याय कूप्याय च वट्याय वट्याय च कूप्याय कूप्याय च वट्याय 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 च वट्याय च वट्याय च वट्याय च वट्याय वट्याय नमो नमश्च वट्याय वट्याय नमः नमो
वर्ष्याय वर्ष्याय नमश्च नमो वर्ष्याय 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 नमो नमो वर्ष्याय च वर्ष्याय नमो नमो वर्ष्याय च वर्ष्याय च वर्ष्याय वर्ष्याय च वर्ष्याय वर्ष्याय च वर्ष्याय वर्ष्याय च वर्ष्याय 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 च वर्ष्याय च वर्ष्याय च वर्ष्याय च वर्ष्याय च वर्ष्याय वर्ष्याय च नमो नमश्च वर्ष्याय वर्ष्याय च नमः नमस्ते नमो मेघ्याय मेघ्याय नमस्ते नमो मेघ्याय नमो मेघ्याय मेघ्याय नमो नमो मेघ्याय च मेघ्याय नमो नमो मेघ्याय च मेघ्याय च मेघ्याय मेघ्याय च विद्युत्याय विद्युत्याय च मेघ्याय मेघ्याय च विद्युत्याय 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 च विद्युत्याय च विद्युत्याय च विद्युत्याय च विद्युत्याय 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 नमो नमस्ते विद्युत्याय विद्युत्याय नमः विद्युत्यायेति विद्युत्याय नमो नमस्ते नमः ईद्रियाय ईद्रियाय नमस्ते नमः ईद्रियाय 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 नमो नमः ईद्रियाय च चेद्रियाय नमो नमः ईद्रियाय च ईद्रियाय च चेद्रियाय ईद्रियाय च दप्याय दप्याय चेद्रियाय ईद्रियाय च दप्याय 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 च दप्याय च दप्याय च दप्याय च दप्याय च दप्याय दप्याय च नमो नमस्ते दप्याय दप्याय च नमः दप्यायेत्या दप्याय नमो नमस्ते नमो वात्याय वात्याय नमस्ते नमो वात्याय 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 नमो नमो वात्याय च वात्याय नमो नमो वात्याय च वात्याय च वात्याय वात्याय च रेश्म्याय रेश्म्याय च वात्याय वात्याय च रेश्म्याय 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 च रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय च रेश्म्याय रेश्म्याय च नमो नमस्ते रेश्म्याय रेश्म्याय च नमः नमश्च नमो वास्तव्याय वास्तव्याय नमश्च नमो वास्तव्याय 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 नमो नमो वास्तव्याय च वास्तव्याय नमो नमो वास्तव्याय च वास्तव्याय च वास्तव्याय वास्तव्याय च वास्तवाय वास्तवाय च वास्तव्याय वास्तव्याय च वास्तवाय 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 च वास्तवाय च वास्तवाय च वास्तवाय च वास्तवाय च वास्तवाय वास्तवाय च वास्तवायेति वास्तुवाय सोमाय सोमाय नमो नमः सोमाय च सोमाय नमो नमः सोमाय च सोमाय च सोमाय सोमाय च रुद्राय रुद्राय च सोमाय सोमाय च रुद्राय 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 च रुद्राय च रुद्राय च रुद्राय च रुद्राय च रुद्राय रुद्राय च नमो नमश्च रुद्राय रुद्राय च नमः नमस्ते नमस्ताम्राय ताम्राय नमस्ते नमस्ताम्राय नमस्ताम्राय ताम्राय नमो नमस्ताम्राय च ताम्राय नमो नमस्ताम्राय च ताम्राय च ताम्राय ताम्राय चारुणाय अरुणाय च ताम्राय ताम्राय चारुणाय चारुणाय अरुणाय च चारुणाय च चारुणाय च चारुणाय च चारुणाय अरुणाय नमो नमः चारुणाय अरुणाय नमः नमश्च नमः शङ्गाय शङ्गाय नमश्च नमः शङ्गाय नमः शङ्गाय शङ्गाय नमो नमः शङ्गाय च शङ्गाय नमो नमः शङ्गाय च शङ्गाय च शङ्गाय शङ्गाय च पशुपतये पशुपतये च शङ्गाय शङ्गाय च पशुपतये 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 च पशुपतये च पशुपतये च पशुपतये च पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतये पशुपतये नमश्च नमः उग्राय उग्राय नमश्च नमः उग्राय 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 नमो नमः उग्राय च सौग्राय नमो नमः उग्राय च उग्राय च सौग्राय उग्राय च भीमाय भीमाय सौग्राय उग्राय च भीमाय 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 च भीमाय च भीमाय च भीमाय च भीमाय भीमाय च नमो नमश्च भीमाय भीमाय च नमः नमस्ते नमो अग्रे वधायाः अग्रे वधाय नमस्ते नमो अग्रे वधाय अग्रे वधाय नमो नमो अग्रे वधाय च चाग्रे वधाय नमो नमो अग्रे वधाय च अग्रे वधाय च अग्रे वधायाः अग्रे वधाय च दूरे वधाय चाग्रे वधायाः अग्रे वधाय च दूरे वधाय अग्रे वधायेत्यग्रे वधाय दूरे वधाय च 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 नमो नमस्ते दूरे वधाय च नमः दूरे वधायेति दूरे वधाय नमो नमस्ते नमो हन्त्रे हन्त्रे नमस्ते नमो हन्त्रे नमो हन्त्रे हन्त्रे नमो नमो हन्त्रे च हन्त्रे नमो नमो हन्त्रे च हन्त्रे च हनीयसे हनीयसे च हन्त्रे च हनीयसे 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 च हनीयसे च हनीयसे च
हनीयसे च नमो नमश्च हनीयसे च नमः नमस्ते नमो वृक्षेभ्यो नमस्ते नमो वृक्षेभ्यः वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो नमो वृक्षेभ्यो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमो हरिकेशेभ्यो वृक्षेभ्यो हरिकेशेभ्यो नमः हरिकेशेभ्यो नमो हरिकेशेभ्यो नमस्ताराय नमो हरिकेशेभ्यो नमस्ताराय ताराय नमो नमस्ताराय ताराय नमः शंभवे नमस्ताराय ताराय नमः शंभवे नमो नमः शंभवे नमो नमः शंभवे शंभवे मयो भवे शंभवे मयो भवे शंभवैति शंभवे मयो भवे च नमो नमश्च मयो भवे च नमः नमश्च नमः शंकराय नमश्च नमः शंकराय नमो नमः शंकराय नमो नमः शंकराय शंकराय मयस्कराय च शंकराय च मयस्कराय मयस्कराय च मयस्कराय नमो नमः मयस्कराय च नमः मयस्करायेति मयः कराय नमो नमः शिवाय नमस्ते नमः शिवाय नमो नमः शिवाय च नमो नमः शिवाय च शिवाय च शिवतराय च शिवतराय नमो नमस्ते शिवतराय च नमः शिवतरायेति शिवतराय नमस्तेत्याय नमस्ते तीर्थ्याय नमो नमस्तीर्थ्याय च तीर्थ्याय नमो नमस्तीर्थ्याय च कुल्याय नमः नमः पार्याय नमश्च नमः पार्याय नमो नमः पार्याय नमो नमः पार्याय नमस्ते नमः प्रधरणाय नमस्ते नमः प्रधरणाय नमो नमः प्रधरणाय नमो नमः प्रधरणाय च प्रधरणायेति प्रातरणाय उत्तरणाय च नमो नमश्चोत्तरणाय च नमः नमश्च नमः आधार्याय नमश्च नमः आधार्याय नमो नमः आधार्याय नमो नमः आधार्याय
सिगत्याय सिगत्याय नमश्च नमः सिगत्याय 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 नमो नमः सिगत्याय सिगत्याय नमो नमः सिगत्याय सिगत्याय तत सिगत्याय सिगत्याय तत् प्रभात्याय प्रभात्याय तत् सिगत्याय सिगत्याय तत् प्रभात्याय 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 जन प्रभात्याय जन प्रभात्याय जन प्रभात्याय प्रभात्याय तत् प्रभात्याय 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 हेति च हिरण्याय हिरण्याय नमो नमः हिरण्याय हिरण्याय नमो नमः हिरण्याय हिरण्याय च हिरण्याय हिरण्याय च प्रपथ्याय प्रपथ्याय च हिरण्याय हिरण्याय च प्रपथ्याय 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 च प्रपथ्याय च प्रपथ्याय च प्रपथ्याय प्रपथ्याय च प्रपथ्याय प्रपथ्याय च नमो नमश्च प्रपथ्याय प्रपथ्याय च नमः प्रपथ्याय प्रपथ्याय नमश्च नमः किकुं शिलाय किकुं शिलाय नमश्च नमः किकुं शिलाय किकुं शिलाय नमो नमः किकुं शिलाय किकुं शिलाय नमो नमः किकुं शिलाय शिलाय किकुं शिलाय किकुं शिलाय दक्षयणाय क्षयणाय किकुं शिलाय किकुं शिलाय दक्षयणाय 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 क्षयणाय दक्षयणाय क्षयणाय नमो नमश्च क्षयणाय क्षयणाय नमः नमस्ते नमः कवर्धिने कवर्धिने नमस्ते नमः कवर्धिने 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 नमो नमः कवर्धिने च कवर्धिने नमो नमः कवर्धिने च कवर्धिने कवर्धिने च पुलस्तये पुलस्तये च कवर्धिने कवर्धिने च पुलस्तये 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 च पुलस्तये च पुलस्तये च पुलस्तये च पुलस्तये पुलस्तये च नमो नमश्च पुलस्तये पुलस्तये च नमः नमो नमश्च नमो गोष्ठ्याय गोष्ठ्याय नमश्च नमो गोष्ठ्याय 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 नमो नमो गोष्ठ्याय गोष्ठ्याय नमो नमो गोष्ठ्याय गोष्ठ्याय च गोष्ठ्याय गोष्ठ्याय च गृह्याय गृह्याय च गोष्ठ्याय गोष्ठ्याय च गृह्याय गोष्ठ्याय गृह्याय गृह्याय च गृह्याय च गृह्याय च गृह्याय च गृह्याय गृह्याय नमो नमः गृह्याय गृह्याय नमः नमस्ते तल्प्याय च तल्प्याय तल्प्याय च गेह्याय गेह्याय च तल्प्याय तल्प्याय च गेह्याय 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 च गेह्याय गेह्याय च नमो नमश्च गेह्याय गेह्याय च नमः नमः काट्याय काट्याय नमस्ते नमः काट्याय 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 नमो नमः काट्याय च काट्याय नमो नमः काट्याय च काट्याय काट्याय गपरेक्षाय गपरेक्षाय काट्याय काट्याय गपरेक्षाय जगत्परेष्ठाय गपरेष्ठाय च जगत्परेष्ठाय च जगत्परेष्ठाय च जगत्परेष्ठाय च गपरेक्षाय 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 नमो नमः गपरेक्षाय गपरेक्षाय नमः गपरेष्ठायेति गपरेष्ठाय नमो नमस्ते नमो हृदयाय हृदयाय नमस्ते नमो हृदयाय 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 नमो नमो हृदयाय च हृदयाय नमो नमो हृदयाय च हृदयाय हृदयाय निवेश्याय निवेश्याय हृदयाय हृदयाय निवेश्याय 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 च निवेश्याय च निवेश्याय च निवेश्याय च निवेश्याय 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 नमो नमः निवेश्याय निवेश्याय नमः निवेश्यायेति निवेश्याय नमस्ते नमः पागुं सव्याय नमस्ते नमः पागुं सव्याय पागुं सव्याय नमो नमः पागुं सव्याय च पागुं सव्याय नमो नमः पागुं सव्याय च पागुं सव्याय पागुं सव्याय पागुं सव्याय रस्याय रस्याय पागुं सव्याय पागुं सव्याय रस्याय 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 च रस्याय च रस्याय च रस्याय च रस्याय रस्याय नमो नमः रस्याय रस्याय नमः नमो नमः नमः शुष्क्याय शुष्क्याय नमश्च नमः शुष्क्याय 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 नमो नमः शुष्क्याय शुष्क्याय नमो नमः शुष्क्याय शुष्क्याय च शुष्क्याय शुष्क्याय च हरित्याय हरित्याय च शुष्क्याय शुष्क्याय च हरित्याय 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 च हरित्याय हरित्याय च नमो नमश्च हरित्याय हरित्याय च नमः नमो नमस्ते नमो लोप्याय लोप्याय नमस्ते नमो लोप्याय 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 नमो नमो लोप्याय च लोप्याय नमो नमो लोप्याय च लोप्याय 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 च लोप्याय च लोप्याय च लोप्याय च लोप्याय लोप्याय
नमो नमश्चोलप्याय नमः नमश्च नमः ऊर्व्यायोर्व्याय नमश्च नमः ऊर्व्याय ऊर्व्यायोर्व्याय नमो नमः ऊर्व्याय च चोर्व्याय नमो नमः ऊर्व्याय च चोर्व्यायोर्व्याय च सूर्व्याय सूर्व्याय चोर्व्यायोर्व्याय च सूर्व्याय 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 च सूर्व्याय च सूर्व्याय च सूर्व्याय च सूर्व्याय च नमो नमश्च सूर्व्याय सूर्व्याय च नमः नमस्ते नमः पर्याय पर्याय नमस्ते नमः पर्याय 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 नमो नमः पर्याय च पर्याय नमो नमः पर्याय च पर्याय च पर्याय पर्याय च वर्ण सत्याय च वर्ण सत्याय च पर्याय पर्याय च वर्ण सत्याय सत्याय वर्ण सत्याय च वर्ण सत्याय च वर्ण सत्याय च वर्ण सत्याय च सत्याय च वर्ण सत्याय वर्ण सत्याय च नमो नमस्ते वर्ण सत्याय च नमः सत्यायेति वर्ण सत्याय नमो नमस्ते नमो भगवानाय नमस्ते नमो भगवानाय गुरुमानाय नमो नमः गुरुमानाय च गुरुमानाय नमो नमः गुरुमानाय च गुरुमानाय च विघ्नते च गुरुमानाय च विघ्नते गुरुमानायेत्यप गुरुमानाय विघ्नते च विघ्नते च भिघ्नते च नमो नमश्च भिघ्नते च नमः नमश्च नमः आख्यदते नमश्च नमः आख्यदते नमो नमः आख्यदते नमो नमः आख्यदते च आख्यदते च प्रख्यदते आख्यदते च प्रख्यदते प्रख्यदते च प्रख्यदते च प्रख्यदते च प्रख्यदते च नमो नमः प्रख्यदते च नमः प्रख्यदते इति प्रख्यदते नमस्ते नमो नमस्ते नमो वः नमो वक्किरिगेभ्यः किरिगेभ्यो नमो वक्किरिगेभ्यः वक्किरिगेभ्यो देवानां किरिगेभ्यो वक्किरिगेभ्यो देवानां किरिगेभ्यो देवानां हृदयेभ्यो देवानां किरिगेभ्यो देवानां हृदयेभ्यो नमः हृदयेभ्यो नमो विक्षीणकेभ्यो नमो हृदयेभ्यो नमो विक्षीणकेभ्यो नमो नमः विक्षीणकेभ्यो नमो विजिन्वत्केभ्यो नमो द्रापे अंधस्पते पतेन्धसो द्रापे अंधस्पते दरिद्रपदे पदे दरिद्रं नीललोहित दरिद्रपदे पदे दरिद्रं नीललोहित दरिद्रं नीललोहित पुरुषाणां
मा रोमो मो अरो अरो मो येषामेषां मो अरो अरो मो येषामेषां मो येषां किङ्किमेषां मो येषां किं मो इति मो येषां किङ्किमेषामेषां किञ्चन किमेषामेषां किञ्चन याते रुद्र याते रुद्र शिवा शिवा रुद्र शिवा रुद्र शिवा तनो शिवा रुद्र शिवा तनो शिवा शिवा तनो शिवा शिवा तनो शिवा शिवा तनो शिवा शिवा विश्वाह भेदि शिवा तनो शिवा विश्वाह भेदि विश्वाह भेदति विश्वाह भेदति शिवा शिवा विश्वाह भेदति विश्वाह भेदति रुद्रस्य शिवा शिवा रुद्रस्य भेषति रुद्रस्य शिवा शिवा रुद्रस्य भेषति रुद्रस्य भेदति तया भेदति रुद्रस्य भेदति तया भेषति तदा नस्तया भेषति तदा नस्तया दया नो मृड जीवसे जीवसे मृडजीवसे जीवसे रुद्राय मागुं रुद्राय तमसे रुद्राय मागुं रुद्राय तमसे रुद्राय तपसे कवर्धिने तपसे रुद्राय तपसे कवर्धिने तपसे कवर्धिने क्षेत्रीराय कवर्धिने तपसे कवर्धिने क्षेत्रीराय कवर्धिने क्षयद्वीराय क्षयद्वीराय कवर्धिने क्षयद्वीराय क्षयद्वीराय प्रभरामहे क्षयद्वीराय प्रभरामहे क्षयद्वीराय भरामहे प्रभरामहे मदिं भरामहे प्रभरामहे मदिं भरामहे मदिं सच्छगं समसद्विपदे द्विपदे असच्छगं समसद्विपदे चतुष्पदे द्विपदे असद्विपदे चतुष्पदे द्विपदे चतुष्पदे विश्वं चतुष्पदे द्विपदे चतुष्पदे विश्वं विश्वं चतुष्पदे विश्वं भट्टं विश्वं चतुष्पदे विश्वं भट्टं विश्वं भट्टं ग्रामे भट्टं विश्वं भट्टं ग्रामे पुष्टं ग्रामे अस्मिन् ग्रामे पुष्टं ग्रामे अस्मिन् ग्रामे अस्मिन्ननातुरमनातुरम् अस्मिन् ग्रामे अस्मिन्ननातुरमित्यनाहातुरम् क्षयद्वीराय नमसा क्षयद्वीराय नमसा क्षयद्वीराय नमसा विधेम नमसा क्षयद्वीराय नमसा विधेम विधेम नमसा विधेम ते विधेम नमसा विधेमते प्रणेदौ
प्रणीतो रुद्र प्रणीतो प्रणेतो रुद्रप्रणेतो प्रणीताविधि प्रणीतो मानो न मानो महान्तं नो मानो महान्तं महान्तं नो न महान्तमुतोत महान्तं नो न महान्तमुत महान्तमुतमामोद महान्तं महान्तमुतमा मोतोतमानो नो मोतोतमानः मानो न मानो अद्भगमद्भगन्नो मानो भगमद्भगन्नो नो भगम्मामाद्भगन्नो नो भगम्मा भगवद्भगम्मानो न भगवद्भगम्मानः मानो नो मामानमुक्षन्तमुक्षन्तन् नो मामानमुक्षन्तन् मुक्षन्तमुक्षन्तन् नमुक्षन्तमुतोक्षन्तन्नो नमुक्षन्तमुता क्षन्तमुतोक्षन्तमुक्षन्तमुतमा मोतोक्षन्तमुक्षन्तमुतमा मोतोतमानो न मोतोतमानः मानो नो मामानमुक्षितमुक्षितन् नो मामानमुक्षितम् मुक्षितमुक्षितन्नो नमुक्षितम् क्षितमित्यक्षिता मानो न मानोवधेर्वधेर्नो मानोवधेः नो नो वधेः पितरं वधेर्नो नो वधेः पितरम् पितरं वधेर्वधेः पितरं मामा पितरं वधेर्वधेः पितरं मामा पितरं मोतोतमा पितरं मोत मोतोतमा मोत मातरं मातरमुतमा मोत मातरं मातरमुतोत मातरं प्रिया मातरमुतोत मातरं प्रियाः प्रिया मातरं प्रिया मामा प्रिया मातरं प्रिया मामा प्रिया मानो नो मा प्रिया मानः मानो नो मानस्तनवस्तनवो नो मानस्तनवः स्तनवो नो रुद्र धनवो नो स्तनवो रुद्र धनवस्तनवो रुद्र धनवस्तनवो मानस्तोके तोके नो मानस्तोके तोके नोनस्तोके धनहे तोके नोनस्तोके धनये तोके तनये मामा तनये तोके तनये मामा तनये मानो नमा तनये मानः नो मामा न आयुष्यायुषि नो मामा न आयुषि आयुष्यायुषि नो न आयुषि मायुषि नो न आयुषि मायुष्यायुषि मानो नो मायुष्यायुषि मानः मानो नो मामा नो गोष नो मामा नो गोषु गोष नो गोष मामा गोष नो गोष मामा गोष मानो नमा गोष मानः मानो नो मामा नो अश्वेश नो मामा नो अश्वेश श्रेष्ठ नो वीरान् मामा वीरान् मानो नमा वीरान् मानः मानो नमा मानो रुद्र नो मानो रुद्र रुद्र भामितो रुद्र भामितः भामितो रुद्र भामितो वधेर् भामितो रुद्र भामितो भामितो वधेर् हविष्मन्तो वधेर् भामितो वधेर् हविष्मन्तः हविष्मन्तो वधेर् हविष्मन्तो नमसा हविष्मन्तो वधेर् हविष्मन्तो नमसा विधेम नमसा हविष्मन्तो नमसा विधेम नमसा विधेम आराधारात्ते गोघ्ने आराधारात्ते गोघ्ने क्षयते वीराय अस्मेते अस्मेते अस्तु रक्षा जनः
देव तदेव ब्रूहि ब्रूहि देव तदेव ब्रूहि देव ब्रूहि ब्रूहि देव देव ब्रूह्यधाध ब्रूहि देव देव ब्रूह्यधा ब्रूह्यधाध ब्रूहि ब्रूह्यधा चाध ब्रूहि ब्रूह्यधा शर्म शर्म नश्च जनः शर्म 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 नो न शर्म हेच्च हेच्च शर्म नो न शर्म हेच्च शर्म यच्छ यच्छ शर्म शर्म यच्छ दिवर्हा दिवर्हा यच्छ शर्म शर्म यच्छ दिवर्हा दिवर्हा यच्छ हेच्छ दिवर्हा दिवर्हा यदि द्विवर्हा सुदग्ग सुदग्ग सुहे सुहे सुदंगट दहदंगट दहदग्ग सुदग्ग सुहे सुहे सुदंगट दहदम सुदंगट दहदंगट दहदग्ग सुदग्ग सुदंगट दहदंगवान अंगवानंगट दहदग्ग सुदग्ग सुदंगट दहदंगवानं दहदंगवानंगट दहदंगट दहदंगवानं मृगं मृगंगवानंगट दहदंगट दहदंगवानं मृगं दहदमिति कर्ता सदं गवानं मृगं मृगंगवानंगवानं मृगण्ण मृगंगवानंगवानं मृगण्ण मृगं मृगण्ण भीमं भीमन्न मृगं मृगण्ण भीमं भीमं भीमन्न भीमो महत्त्वं महत्त्वं भीमन्न भीमो महत्त्वं भीममुपहत्तमुपहत्तं भीमं भीममुपहत्तमुग्रमुग्रमुपहत्तं भीमं भीममुपहत्तमुग्रं उग्रमित्युग्रं चरित्रे रुद्र रुद्रस्तवानो चरित्रे रुद्रस्तवानो हन्यमन्यग्रस्तवानो अन्यमन्यग्रस्तवानो अन्यन्ते ते अन्यग्रस्तवानो अन्यन्ते ते अन्यमन्यन्ते अस्मत्ते अन्यमन्यन्ते अस्मदस्मत्ते ते अस्मन्यन्यस्मत्ते ते निबन्धु निबन्धु सेनाः सेनाः सेनानिति सेनाः परिपरिणो रुद्रस्य नः परिपरिणो रुद्रस्य हेति रुद्रस्य नाना रुद्रस्य हेतिः रुद्रस्य हेतिर्वणक्तु हेति रुद्रस्य हेतिर्वणक्तु हेतिर्वणक्तु परिपरिवणक्तु हेतिर्वणक्तु परिपरिवणक्तु देहस्य दुर्मदिर्मदिस्त्रेढस्य परिपरित्रेढस्य दुर्मदिः वृक्षे वृक्षे परमे परमे वृक्षायुधमायुधं वृक्षे परमे परमे वृक्षायुधं वृक्षायुधमायुधं वृक्षे वृक्षायुधं निधाय निधायायुधं वृक्षे वृक्षायुधं निधाय आयुधं निधाय निधायायुधमायुधं निधाय कृत्यं कृत्यं निधायायुधमायुधं निधाय कृत्यं निधाय कृत्यं कृत्यं निधाय निधाय कृत्यं वसानो वसानः कृत्यं निधाय निधाय कृत्यं वसानः निधायेति निधाय कृत्यं वसानो वसानः कृत्यं कृत्यं वसान आवसानः कृत्यं कृत्यं वसान आवसानः वसानो वसानः जल जल वसानो वसान आजल आजल जलाजल विनागं विनागं जलाजल विनागं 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 जल जल विनागं बिभ्रत् बिभ्रत् विनागं जल जल विनागं बिभ्रत् विनागं बिभ्रत् बिभ्रत् विनागं विनागं बिभ्रदा बिभ्रत् विनागं विनागं बिभ्रदा बिभ्रदा बिभ्रत् बिभ्रदा गहि गह्या बिभ्रत् बिभ्रदा गहि आगहि गह्या गहि गहि दविलोहि दविलोहि
విలోహిత విగిరిత విగిరిత విలోహిత నమో నమో విలోహిత విగిరిత విగిరిత విలోహిత నమః విలోహిత నమో నమో విలోహిత విలోహిత నమస్తే తే నమో విలోహిత విలోహిత నమస్తే నమస్తే తే నమో నమస్తే అస్తు తే నమో నమస్తే అస్తు దేహస్తు దేహస్తు భగవో భగవో అస్తు దేహస్తు భగవః భగవో భగవో అస్తు భగవః భగవః तेजायास्ते सहस्रगं सहस्रं तेजायास्ते सहस्रं हे सहस्रगं सहस्रं ते सहस्रगं हेतयो हेतय सहस्रं ते सहस्रगं हेतयः सहस्रगं हेतयो हेतय सहस्रगं सहस्रगं हेतयोन्यमन्यगं हेतय सहस्रगं सहस्रगं हेतयोन्य हेतयोन्यमन्यगं हेतयो हेतयोन्यमस्मदस्मदन्यगं हेतयो हेतयोन्यमस्मद अस्मदस्मदन्यमन्यमस्मन्निन्यस्मदन्यमन्यमस्मन्नि अस्मन्निन्यस्मदस्मन्नः बन्धुः बन्धुन्यस्मदस्मन्नः बन्धु बन्धु निनिवबन्धुतास्ताव बन्धु निनिवबन्धुताः बन्धुतास्ताः बन्धुः बन्धुताः रायदिताः सहस्राणि सहस्रधा सहस्रधा सहस्राणि सहस्राणि सहस्रधा बाहुवोर्बाहुवोः सहस्रधा सहस्राणि सहस्राणि सहस्रधा बाहुवोः सहस्रधा बाहुवोर्बाहुवोः सहस्रधा सहस्रधा बाहुवोस्तव तव बाहुवोः सहस्रधा सहस्रधा बाहुवोस्तव सहस्रधेति सहस्राधा बाहुवोस्तव तव बाहुवोर्बाहुवोस्तव हेतयो हेतयस्तव बाहुवोर्बाहुवोस्तव हेतयः हेतयो हेतयस्तव तव हेतयः हेतय इति हेतयः तासामीशानस्ताशान्ताशामीशानो भगवो भगवहीशानस्ताशान्ताशामीशानो भगवः ईशानो भगव भगव ईशान ईशानो भगवः पराचीना पराचीना भगव ईशान ईशान भगवः पराचीना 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 भगवो भगवः पराचीना मुखा मुखा पराचीना भगवो भगवः पराचीना मुखा भगव इति भगवः पराचीना मुखा मुखा पराचीना पराचीना मुखा कृति कृति मुखा पराचीना पराचीना मुखा कृति सहस्राणि सहस्रजः सहस्रजः सहस्राणि सहस्राणि सहस्रजो ये ये सहस्रजः सहस्राणि सहस्राणि सहस्रजो ये ये सहस्रः सहस्रजो ये रुद्रा रुद्रा ये सहस्रः सहस्रजो ये रुद्रा सहस्रशैति सहस्रांशः ये रुद्रा रुद्रा ये रुद्राध्यति रुद्रा ये रुद्राधि रुद्राध्यति रुद्रा रुद्राधिभूम्यां भूम्यामधि रुद्रा रुद्राधिभूम्या भूम्यामधि भूम्या भूम्यामिति भूम्या तेषां सहस्रयोजने सहस्रयोजने तेषां सहस्रयोजने वावसहस्रयोजने तेषां सहस्रयोजने सहस्रयोजने भावसहस्रयोजने सहस्रयोजने वधन्वानि धन्वान्यव सहस्रयोजने सहस्रयोजने वधन्वानि सहस्रयोजने हि सहस्रयोजने वधन्वानि धन्वान्यव वधन्वानि धन्वसि धन्वसि धन्वान्यव वधन्वानि धन्वसि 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 धन्वानि धन्वानि धन्वसि धन्वसीति धन्वसि महत्यस्मिन् महत्यर्नवे नवे महत्यस्मिन् महत्यर्नवे महत्यर्नवे नवे महति महत्यर्नवेन्दरिक्षेन्दरिक्षे नवे महति महत्यर्नवेन्दरिक्षे अंतरिक्षे नवे नवे भवा अंतरिक्षे नवे नवे अंतरिक्षे भवा अंतरिक्षे भवा भवा अंतरिक्षे अंतरिक्षे भवा यदि भवा अंतरिक्षे अंतरिक्षे भवा अधे भवा भवाधे अधे देवा श्रीगंधा श्रीगंधा नीलग्रीवा नीलग्रीवा श्रीगंधा सर्वा सर्वा श्रीगंधा नीलग्रीवा नीलग्रीवा श्रीगंधा सर्वा नीलग्रीवा इति नीलग्रीवाः सर्वा सर्वा श्रीगंधा श्रीगंधा सर्वाधः सर्वा श्रीगंधा श्रीगंधा सर्वाधः इति श्रीकण्ठाः सर्वा सर्वाधः क्षमाधराः क्षमाधराः सर्वाधः सर्वाधः क्षमाधराः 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 नीलग्रीवा श्रीकण्ठाः श्रीकण्ठा नीलग्रीवा नीलग्रीवा श्रीकण्ठादिवन्दिवगौ श्रीकण्ठा नीलग्रीवा नीलग्रीवा श्रीकण्ठादिवं नीलग्रीवा नीलग्रीवा श्रीकण्ठादिवन्दिवगौ श्रीकण्ठाः श्रीकण्ठादिवगौ रुद्रा रुद्रादिवगौ श्रीकण्ठाः श्रीकण्ठादिवगौ रुद्राः रुद्रा रुद्रादिवन्दिवगौ रुद्रा उपश्रुता उपश्रुता रुद्रादिवन्दिवगौ रुद्रा उपश्रुताः उपश्रुता रुद्रा रुद्रा उपश्रुता उपश्रुता इत्युपश्रुताः वृक्षेण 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 सुस्मिन्दरा सुस्मिन्दरा वृक्षेण वृक्षेण सुस्मिन्दरा वृक्षेण सुस्मिन्दरा
सस्मिञ्जरा वृक्षेषु वृक्षेषु तस्मिञ्जरा नीलग्रीवा नीलग्रीवा सस्मिञ्जरा वृक्षेषु वृक्षेषु तस्मिञ्जरा नीलग्रीवा सस्मिञ्जरा नीलग्रीवा नीलग्रीवा सस्मिञ्जरा सस्मिञ्जरा नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा सस्मिञ्जरा सस्मिञ्जरा नीलग्रीवा विलोहिता नीलग्रीवा विलोहिता विलोहिता नीलग्रीवा नीलग्रीवा विलोहिता नीलग्रीवा नीलग्रीवा भूतानां भूतानां ये भूतानामधिपतयो भूतानां ये भूतानामधिपतयः भूतानामधिपतयो भूतानामधिपतयो विशिखासो विशिखासोऽधिपतयो भूतानामधिपतयो विशिखासोऽधिपतयो विशिखासकवर्तिनो विशिखासोऽधिपतयो कवर्तिनो विशिखासकवर्तिनः श्रीघासः नैष्वन्नेषु ये अन्येषु विविध्यन्ति विविध्यन्त्यन्नेषु ये अन्येषु विविध्यन्ति विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति पात्रेषु पात्रेषु विविध्यन्त्यन्नेष्वन्नेषु विविध्यन्ति पात्रेषु विविध्यन्ति पात्रेषु पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु पिबतः पिबतः पात्रेषु विविध्यन्ति विविध्यन्ति पात्रेषु पिबतः पिबतः पात्रेषु पात्रेषु पिबतो जनान् जनान् पिबतः पात्रेषु पात्रेषु पिबतो जनान् पिबतो जनान् जनान् ये प्रसां प्रसां ये प्रसां प्रसरक्षय प्रसरक्षय प्रसां ये प्रसां प्रसरक्षयः पदां प्रसरक्षयः प्रसरक्षयः पदां पदां प्रसरक्षय ऐलभृता ऐलभृता प्रसरक्षय पदां पदां प्रसरक्षय ऐलभृता ऐलभृता प्रसरक्षय प्रसरक्षय ऐलभृता यप्यतो यप्यतो ऐलभृता प्रसरक्षय प्रसरक्षय ऐलभृता यप्यतः रक्षय इति मध्ये अक्षयः यप्यतो यप्यतो ऐलभृता ऐलभृता यप्यतः यप्यतः तीर्थानि प्रचलन्ति प्रचलन्ति तीर्थानि तीर्थानि प्रचलन्ति सृगावन्तः सृगावन्तः प्रचलन्ति तीर्थानि तीर्थानि प्रचलन्ति सृगावन्तः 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 प्रचलन्ति प्रचलन्ति सृगावन्तो षङ्गिनो षङ्गिनः सृगावन्तः प्रचलन्ति सृगावन्तो षङ्गिनः प्रचलन्तीति प्राचलन्ति सृगावन्तो षङ्गिनो षङ्गिनः सृगावन्तः सृगावन्तो षङ्गिनः सृगावन्त इति सृगावन्तः एतावन्त एतावन्तो यो य एतावन्तश्च एतावन्तो ये य एतावन्तश्च एतावन्तश्च एतावन्तः एतावन्तश्च भोजागं सभोजागं सश्चैतावन्तः एतावन्तश्च भोजागं भोयागं सभोयागं सश्च भोयागं सश्च भोयागं सश्च भोयागं सश्च भोजागं सश्च भोजागं सभोजागं सश्च भोजागं सभोजागं सश्च दिशो रुद्रा रुद्रादिशश्च दिशो रुद्रा रुद्रादिशो दिशो रुद्रादिस्थिरे विदस्थिरे रुद्रादिशो दिशो रुद्रादिस्थिरे रुद्राविदस्थिरे विदस्थिरे रुद्रा रुद्राविदस्थिरे सहस्रयोजने सहस्रयोजने तेषां तेषां सहस्रयोजने वावसहस्रयोजने तेषां तेषां सहस्रयोजने सहस्रयोजने वावसहस्रयोजने सहस्रयोजने धन्वाणि धन्वाणि सहस्रयोजने सहस्रयोजने धन्वाणि सहस्रयोजन इति सहस्रयोजने धन्वाणि वावधन्वाणि धन्मसि धन्वाणि वावधन्वाणि धन्मसि धन्वानि धन्मसि धन्मसि धन्वानि धन्वानि धन्मसि रुद्रेभ्यो रुद्रेभ्यो नमो नमः रुद्रेभ्यो ये ये रुद्रेभ्यो नमो नमः रुद्रेभ्यो ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्यां पृथिव्यां ये रुद्रेभ्यो रुद्रेभ्यो ये पृथिव्यां ये पृथिव्यां पृथिव्यां ये पृथिव्यां ये पृथिव्यां ये पृथिव्यां ये पृथिव्यां पृथिव्यां ये अंतरिक्षे अंतरिक्षे ये पृथिव्यां पृथिव्यां ये अंतरिक्षे अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे ये अंतरिक्षे अंतरिक्षे ये पृथ्वी ये अंतरिक्षे अंतरिक्षे ये दिवी ये दिविये दिविये शांगे शां दिविये दिविये शां ये शांगे शां दिविये शामन्नं ये शां दिविये शामन्नं ये शामन्नं ये शामन्नं वातो वातो ये शामन्नं वातः वातो नमन्नं वातो वर्षं वर्षं वातो नमन्नं वातो वर्षं वातो वर्षं वर्षं वातो वातो वर्षमिषम इषवो वर्षं वातो वातो वर्षमिषवः वैषवो वर्षं वर्षमिषवस्तेभ्यस्ते वैषवो वर्षं वर्षमिषवस्तेभ्यः इषवस्तेभ्यस्ते भगिषमगिषमस्ते द्वादशतशते भगिषमगिषमस्ते भ्यो दश दशतेभ्यस्तेभ्य
प्राजेभ्यस्तेभ्यो दश प्राचीः प्राजेकः दक्षिणा दक्षिणा प्राजेकः दक्षिणा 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 दश दश दक्षिणा दश दश दक्षिणा दश दश दक्षिणा दश दक्षिणा दश दक्षिणा दक्षिणा दश प्रदेशेः प्रदेशेभ्यः दक्षिणा दक्षिणा दश प्रदेशेः प्रदेशेः प्रदेशे दश दश प्रदेशे दश दश प्रदेशे दश दश प्रदेशे दश प्रदेशे दश दश प्रदेशेः प्रदेशे दशो देशे दश प्रदेशे प्रदेशे दशो देशेः दशोदेशे रुदेशे दश दशोदेशे दश दशोदेशे दश दशोदेशे दश देशे दश दशो देशे देशे दशोर्ध्वा देशे दशोर्ध्वा ऊर्ध्वा दश दशोर्ध्वास्तेभ्यस्तेभ्य ऊर्ध्वा दशोर्ध्वास्तेभ्यः ऊर्ध्वास्तेभ्यस्तेभ्य ऊर्ध्वा ऊर्ध्वास्तेभ्यो नमस्तेभ्य ऊर्ध्वा ऊर्ध्वास्तेभ्यो नमः तेभ्यो नमो नमस्तेभ्यस्तेभ्यो नमस्ते ते नमस्तेभ्यस्ते नमस्ते नमस्ते ते नमो नमस्ते नमस्ते नमो नमस्ते नः तेनो नस्ते तेनो मृडयन्तु मृडयन्तु नस्ते तेनो मृडयन्तु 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 ते मृडयन्तु मृडयन्तु ते मृडयन्तु ते मृडयन्तु मृडयन्तु ते हयन्ते मृडयन्तु मृडयन्तु ते द्विष्मो ययन् द्विष्मो यो यो द्विष्मो ययन् द्विष्मो यः यश्च तयो द्विष्मो यश्च यश्च नो नस्तयो यश्च नः नश्च नो द्वेष्टि द्वेष्टि नश्च नो द्वेष्टि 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 नो द्वेष्टि दन्दं द्वेष्टि नो द्वेष्टि द्वेष्टिदन्दं द्वेष्टि द्वेष्टिदम्बो वस्तं द्वेष्टि द्वेष्टिदम्बः दम्बो वस्तन्दं भोजं भेजं भे वस्तन्दं भोजं भे जम्भे वो जम्भे ददामि ददामि जम्भे वो जम्भे ददामि जम्भे दधामि दधामि जम्भे जम्भे दधामि ददामि ददामि त्र्यम्बकं यजामहे यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिकं सुगन्धिं यजामहे त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धे यजामहे सुगन्धिकं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनकं सुगन्धिं यजामहे यजामहे सुगन्धिं पुष्टिवर्धनं पुष्टिवर्धनं सुगन्धिकं सुगन्धिं पुष्टिवर्धनं सुगन्धिमिति सुगन्धे पुष्टिवर्धनमिति पुष्टिवर्धनं पारुकमिव बन्धनात् बन्धनादिवोर्पारुकमिव बन्धनात् बन्धनादिवेव बन्धनान् मृत्योर्बन्धनादिवेव बन्धनान् बन्धनान् मृत्योर्बन्धनात् बन्धनान् मृत्योर्मुक्षीय मुक्षीय मृत्योर्बन्धनात् बन्धनात् मृत्योर्मुक्षीय मुक्षीय मृत्योर्मुक्षीय मुक्षीय मृत्योर्मुक्षीय मुक्षीय मुक्षीय मामृतादमृता मुक्षीय मामृतादमृतान् अमृतादित्यमृतात् रुद्रो यो रुद्रो अग्नौ रुद्रो यो रुद्रो अग्नौ रुद्रो अग्नौ यो अग्नौ रुद्रो अग्नौ यः अग्नौ यो अप्सुयो अग्नौ यो अप्सु अप्सुयो यो अप्सुयो यो अप्सुयो यो अप्सुयः रुद्राय
रुद्राय रुद्राय तस्मै तस्मै रुद्राय नमो नमो रुद्राय तस्मै तस्मै रुद्राय नमः रुद्राय नमो नमो रुद्राय रुद्राय नमो अस्तु अस्तु नमो रुद्राय रुद्राय नमो अस्तु नमो अस्तु अस्तु नमो नमो अस्तु अस्वेद्यस्तु मे देवादुर देवादुर मे धीवादुः मे देवादुर मे देवादुश्च देवादुर मे देवादुश्च देवादुश्च देवादुर देवादुश्च मे देवादुर देवादुश्च मे दीर्घायुत्वं दीर्घायुत्वं मे दीर्घायुत्वं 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 मे दीर्घायुत्वं दीर्घायुत्वं मे दीर्घायुत्वं च दीर्घायुत्वं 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 च मे दीर्घायुत्वं दीर्घायुत्वं च मे दीर्घायुत्वमिति मित्रं मे सदमेन मित्रं मित्रं मे मेन मित्रं च जान मित्रं मे मेन मित्रं च मित्रं च जान मित्रमन मित्रं च मे जान मित्रमन मित्रं च मे च मे भयं भयं मे च मे भयं भयं मे भयं च भयं मे भयं च भयं च भयं भयं च मे च भयं भयं च मे सुखगं सुखं मे च मे सुखं सुखं मे सुखं च सुखं मे सुखं च सुखं च सुखगं सुखं च मे च सुखगं सुखं च मे मे शयनगं शयनं मे च मे शयनं मे शयनगं शयनं मे शयनं च शयनं मे शयनं च शयनं च शयनगं शयनं च मे च शयनगं शयनं च मे मे सोषा सोषा मे मे सोषा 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 मे सोषा च सोषा मे सोषा च सोषा च सोषा सोषा च मे च सोषा सोषा च मे सोषेति सो उषा मे सुदिनगो सुदिनं मे च मे सुदिनं सुदिनगो सुदिनं मे सुदिनं च सुदिनं मे सुदिनं च सुदिनगो सुदिनं च मे च सुदिनगो सुदिनं च मे सुदिनमिति सो